पुनरेकवारं भवतां सर्वेषां संस्कृत ईपीजी पाठशालायां स्वागतं व्याहरामि। अहं यदुवीरस्वरूपशास्त्री राष्ट्रीयसंस्कृतसंस्थानस्य लखनऊ परिसरे व्याकरणविभागे प्राध्यापकोऽस्मि। अधुना संस्कृतवाक्यसंरचना विषयक तृतीये अध्याये के विषयाः सन्ति, अमीषां विषयाणां विषये इदानीं चर्चा क्रियते। अस्मिन् तृतीये अध्याये वाक्यनिर्माणार्थं कारकस्य नितान्तम् आवश्यकता वर्तते। अतः अस्मिन् तृतीये अध्याये कारकस्य विषये चर्चा कृता अस्ति। एवमेव व्यवहारकाले अस्माभिः सर्वैरपि त्रिधा प्रयोगाः क्रियन्ते: कर्मणि प्रयोगाः, भावे प्रयोगाः, कर्तरि प्रयोगाश्च। एतेषां समेषामपि प्रयोगाणां विषये अत्र चर्चा कृता अस्ति। कर्मणि प्रयोगाः कथम् अस्माभिः निर्मेयाः, भावे प्रयोगाः अस्माभिः कथं निर्मेयाः, कर्तरि प्रयोगाश्च कथं निर्मेयाः इत्यादिकम् अस्मिन् अध्याये अस्माभिः चर्चितमस्ति। किञ्च धातुविषयकपि चर्चा कृता अस्ति। धातूनां कथं प्रयोगः कर्तव्यः। अन्ते अस्य अध्यायस्य वाक्ये पदक्रम व्यवस्था, अर्थात अस्माभिः यदा वाक्यानि प्रयुज्यन्ते तेषु वाक्येषु कस्य पदस्य कस्मिन् स्थाने अवस्थितिः भवेत् इत्यादिका अपि चर्चा अस्मिन् अध्याये कृता वर्तते। किञ्च धात्वर्थः कः, तिङर्थः कः, उक्तार्थानाम् अप्रयोगः, प्रथमा विभक्ति, द्वितीया विभक्ति, उपपद विभक्ति च अस्मिन् अध्याये विशेषरूपेण चर्चिता अस्ति। अतः इदानीं वयं क्रमेण इमान् सर्वानपि विषयान् पश्यामः। तर्हि भवन्तः ध्यानेन श्रोष्यन्ति इति अहं विश्वस्मि। संस्कृतभाषायां वाग्व्यवहारकाले त्रिधा प्रयोगः अस्माभिः क्रियन्ते। अतः अमीषां त्रिविधप्रयोगाणां विषये ज्ञानं सुतराम् अपेक्षते। ते च कर्तरि प्रयोगाः, कर्मणि प्रयोगः, भावे प्रयोगाश्च इति पूर्वमेव मया प्रतिपादितं। प्रयोगत्रयमिदम् अनभिते इति पाणिनिसूत्रमूलकमेव। अतः क्रमेण एतेषां विषये उपन्यस्यते। तत्र आदौ कर्मणि प्रयोगः कथं विधेयः, अर्थात् कर्मणि प्रयोगाणां निर्माणं कथम् अस्माभिः विधेयम् इति अत्र चर्चा अस्ति। कर्मार्थे तिङः कृतः वा प्रयोगः कर्मणि प्रयोगः उच्यते। यदा तिङ् प्रत्ययेन कृत् प्रत्ययेन वा कर्म अभिहितं भवति तदा कर्मवाचकात् प्रातिपदिकात् कर्मसंज्ञा सत्त्वेपि कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिर्न प्रवर्तते, किन्तु प्रातिपदिकार्थे प्रथमा एव इति। तथा भूतं वाक्यं कर्मणि वाक्यम् इति व्यवहारः। यथा भक्तेन हरिः भज्यते, अत्र वाक्ये ते इति प्रत्ययेन कर्म उक्तं। कर्मणः अभिहितत्वेपि अर्थात् कर्मणः उक्तत्वेपि हरिरूप प्रातिपदिकार्थस्य विद्यमानत्वात् प्रातिपदिकार्थे प्रथमा एव भवति, न तु कर्मणि द्वितीया। एवमेव भक्तेन हरिः भक्तः इति वाक्येपि अक्तप्रत्ययेन कर्मणः उक्तत्वात् कर्मवाचक हरिशब्दात् न द्वितीया, किन्तु अभिहिते कर्मणि प्रातिपदिकार्थे प्रथमा एवेति। अत्र सारत्वेन वक्तुं शक्यते कर्मणि प्रयोगे क्रियापदं कर्मानुसारं भवति। यदि कर्मपदम् एकवचनं तदा क्रियापदमपि एकवचनबोधिका भवति। यदि कर्मपदं द्विवचनबोधकं तदा क्रियापदम् अपि तथैव आयाति। यथा भक्तेन हरि भक्तौ, भक्तेन हरयः भक्ताः इत्यादि। अत्र इमानि वाक्यानि परिशीलयन्तु।
बालेन पाठः पठ्यते, तेन श्लोकः लिख्यते, रामेण फलं खाद्यते, अस्माभिः दुर्जनः निन्द्यते, तैः दुर्गुणाः त्यज्यन्ते, भक्तैः देवः नम्यते, राज्ञा प्रजाः रक्ष्यन्ते, सुधया पाठौ पठ्येते, याचकेन देवाः अर्च्यन्ते, त्वया कथाः लिख्यन्ते। एषु सर्वेषु वाक्येषु क्रियापदं कर्मानुसारं प्रयुक्तं दृश्यते। कर्मणि प्रथमैकवचनादिविभक्तयः सन्ति, कर्तरि तु तृतीय एकवचनादिविभक्तयः इति अत्र विशेषः भवति। अत्र भवद्भिः दृष्टं यत् तिङन्तरूपाणि आत्मनेपदिषु सन्ति। इमानि रूपाणि च सर्वेषु लकारेषु भवन्ति, किञ्च कर्तरितिङन्तरूपाणि परस्मैपदिषु भवन्ति। अतः कर्तरितिङन्तपेक्षया कर्मणि तिङन्तरूपाणि भिन्नानि भवन्ति। एवमेव अन्येषु लकारेषु अपि कर्मणि प्रयोगाः स्वयमेव ज्ञेयाः। सर्वेषु लकारेषु कर्मणि रूपाणि अस्माभिः अग्रे रूपचन्द्रिकातः ज्ञेयानि। अत्र तु केवलं कानिचित् रूपाणि प्रोच्यन्ते। सर्वेष्वपि धातुषु कर्मणि प्रयोगे यकारः मध्ये आयाति, शुद्ध धातोः मध्ये यकारः आयाति। यथा लिख धातोः ते प्रत्यय मध्ये यकारः योज्यते चेत् कर्मणि रूपं भवति, यथा लिख्यते, पठ्यते, गम्यते इत्यादि। अतः एतदनुरोधेन अन्येषां धातूनां कर्मणि रूपाणि अपि भवद्भिः ऊहितव्यानि। अत्र एतदपि ज्ञेयमस्ति यत् कर्मणि प्रयोगाः केवल सकर्मकधातूनां प्रयोगे एव भवन्ति, न तु अकर्मकधातूनां प्रयोगे। अकर्मकधातूनां प्रयोगे तु भावे प्रयोगा एव भवन्ति। तर्हि किं नाम सकर्मकत्वम् अकर्मकत्वं च इति अस्माकीना जिज्ञासा जायते। तर्हि उच्यते कर्तृपदसहितं क्रियापदम् उद्दिश्य किम् इति यदा प्रश्नं कुर्मः तदा यदि उत्तरं प्राप्यते तर्हि तत् क्रियापदं सकर्मकं भवति। यत्र च किम् इत्यस्य उत्तरं न लभ्यते तत् क्रियापदम् अकर्मकं भवति इति सामान्येन सकर्मकत्वम् अकर्मकत्वं वयं ज्ञातुं प्रभवामः। एवं रीत्या कर्मणि प्रयोगाः अत्र अवसिताः, अर्थात् कर्मणि प्रयोग विषये चर्चा अवसिता। एतर्हि भावे प्रयोग विषये जानीमः। भावे प्रयोगः भावार्थे तिङः कृतः वा प्रयोगः भावे प्रयोगः इत्युच्यते। यदा तिङ् प्रत्ययेन कृत् प्रत्ययेन वा भावः भावानां धात्वर्थः व्यापारः अभिहितः भवति, न तु कर्ता, तदा कर्तृवाचकात् प्रातिपदिकात् कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया विभक्तिः जायते। यतः कर्ता अनभितः भवति, यथा देवदत्तेन भूयते, चैत्रेण शयितम्। अत्र उभयोः वाक्ययोः क्रमेण ते इति तिङ् प्रत्ययेन अक्त इति कृत् प्रत्ययेन च भावः अभिहितः उक्तः, न तु कर्ता। अतः कर्तृकरणयोस्तृतीया इति सूत्रेण कर्तरि तृतीया जायते। अत्र एष विशेषः। भावे प्रयोगे क्रिया सर्वदा एकवचनबोधिका एव भवति, किञ्च धातवः द्विधा सन्ति, सकर्मकाः अकर्मकाश्चेति। तत्र सकर्मकेभ्यः धातुभ्यः एव कर्मणि कर्तरि च तिङ् प्रत्ययाः जायन्ते। अकर्मकेभ्यः धातुभ्यस्तु भावे कर्तरि च प्रत्ययानाम् उत्पत्तिः भवति। अकर्मकधातुभ्यः कर्मणि तिङ् प्रत्ययाः न प्रवर्तन्ते इति। कर्तरि कर्मणि च धातूनां रूपाणि दशसु लकारेषु भिन्नानि भवन्ति। भावे इमानपि उदाहरणानि भवन्तः परिशीलयन्तु। यथा शिशुना हस्यते, बालकैः धाव्यते, छात्रैः स्थीयते, मनुष्येण भाष्यते, शिशुना रुद्यते, अस्माभिः भूयते, पक्षिभिः उड्डीयते। एते सर्वेपि प्रयोगाः भावे प्रयोगाः भवन्ति। अत्र प्रदत्तेषु उदाहरणेषु तिङन्तक्रियापदं सर्वत्र प्रथमपुरुषे एकवचने एव वर्तते। यत्र अकर्मकधातवः प्रयुज्यन्ते तत्र भावे प्रयोगः भवति इति व्यवस्था। यदा क्रिया भावं बोधयति तदा भावे प्रयोगः,
भावे प्रयोगे सदा क्रियापदे एकवचनम एव भवति इति अस्माभिः न विस्मर्तव्यम्। यतो हि अकर्मक धातूनां प्रयोगे क्रियापदं कर्मणः अपेक्षां न करोति इति हेतोः भावे क्रियापदस्य अन्यस्मिन् वचने पुरुषे वा प्रयोगः न संभवति। यत्र क्रियया भावः अर्थात धात्वर्थः व्यापारः उच्यते सः भावे प्रयोगः भवति इति पूर्वं प्रोक्तमेव। अकर्मक धातौ एव भावे प्रयोगः इत्यपि ज्ञेयं। भावे प्रयोगे लट् लकारे मूल धातोः या तदनन्तरं ते योज्यते चेत् तदा भावतिगन्तं पदं निष्पद्यते इति। भावे रूपाणि कर्मणि रूपाणि वद्भवन्ति। यथा कर्मणि लिख्यते, लिख्येते, लिख्यन्ते, लिख्यसे, लिख्येथे, लिख्यध्वे, लिख्ये, लिख्यावहे, लिख्यामहे इति। किन्तु एतद् ज्ञेयमस्ति रूपाणि समानानि एव भवन्ति, किन्तु भावे तेषामेव धातूनां रूपाणि भवन्ति ये धातवः अकर्मकाः भवन्ति। सकर्मक धातोः रूपं यदि भवन्तः कर्मणि इव चालयन्ति तदानीं तानि रूपाणि कर्मणि रूपाण्येव भवन्ति, न तु भावे। एवं रीत्या भावे प्रयोगा भवन्तः कर्तुं शक्नुवन्ति। अधुना कर्तरि प्रयोग विषये अस्माभिः चर्चा क्रियते। कर्तृर्थे तिङः कृता वा प्रयोगः कर्तरि प्रयोगः उच्यते। यदा तिङ् प्रत्ययेन कृत् प्रत्ययेन वा कर्ता अभिहितः तन्नाम उक्तः भवति तदा कर्तृवाचकात् प्रातिपदिकात् परं कर्तृ संज्ञकत्वेपि कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया विभक्ति न प्रवर्तते, अपितु अभिहिते इति कृत्वा प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण तत्र प्रथमा विभक्ति जायते। यथा भक्तः भजति अथवा भक्तः भक्तवान्। भक्तः भजति इति उदाहरणं तिङ् प्रत्ययेन कर्तुः अभिधानस्य, भक्तः भक्तवान् इत्यत्र तु अक्तप्रत्ययेन कर्म उक्तं कर्ता अनुक्तः। अतः इत्यादौ प्रथमवाक्ये भजति इति तिङन्ते ति प्रत्ययेन कर्ता अभिहितः, अतः कर्तृसंज्ञकात् भक्तशब्दात् न तृतीया विभक्तिः अपितु कर्तुः उक्तत्वात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण प्रथमा विभक्ति जायते। भक्तः भक्तवान् इति द्वितीयवाक्ये तु अक्तवतु प्रत्ययेन च कर्ता अभिहितः अस्ति, तस्मात् कर्तृवाचकात् भक्तशब्दात् न तृतीया अपितु प्रातिपदिकार्थमात्रे प्रथमा एवेति। अत्र सारत्वेन एवं वक्तुं शक्यते, कर्तरिप्रयोगे क्रियापदं कर्तृनुसारम् आयाति। वाक्ये कर्ता प्रथमपुरुषैकवचनस्य यदि अस्ति तदा क्रियापदमपि प्रथमपुरुष एकवचनबोधिका भवति इति। यदि कर्तृपदं द्विवचनबोधकं तदा क्रियापि द्विवचनबोधिका भवति। यथा भक्तः भजति, भक्तौ भजतः, भक्ताः भजन्ति इत्यादि। मध्यमपुरुषे उत्तमपुरुषेपि एवमेव ज्ञेयं। कर्तरिप्रयोगाः कर्मणि प्रयोगाः भावे प्रयोगाः इति विषये अस्माभिः अधीतम्। अधुना धातुरूपविषयक चर्चा प्रस्तूयते। संस्कृते तिङन्तपदानां द्विविधं रूपं परिलक्ष्यते। एकं परस्मैपदिरूपम् अन्यच्च आत्मनेपदिरूपम् इति। अर्थात् केभ्यश्चित् धातुभ्यः परस्मैपदसंज्ञकाः तिङ् प्रत्ययाः भवन्ति, केभ्यश्चित् धातुभ्यस्तु आत्मनेपदसंज्ञकाः प्रत्ययाः भवन्ति, केभ्यश्चित्तु उभयपदसंज्ञकाः प्रत्ययाः भवन्ति इति। यथा परस्मैपद धातुरूपं भवति भवतः भवन्ति भवसि भवता भवत भवामि भवामः भवामः इति लट्लकारे रूपाणि भवन्ति। आत्मनेपदी धातुरूपं तु मोदते मोदेते मोदन्ते मोदसे मोदेथे मोदध्वे मोदे मोदावहे मोदामहे इति लट्लकारे रूपाणि भवन्ति। उभयपदी धातुरूपं यथा याच धातु उभयपदी वर्तते, अतः अस्य धातोः रूपाणि आत्मनेपदिषु परस्मैपदिषु च भवन्ति। यथा याचति याचतः याचन्ति, याचसि याचथः याचथ, याचामि याचावः याचामः इति परस्मैपदरूपाणि सन्ति।
याचते याचेते याचन्ते याचसे याचेथे याचध्वे याचे याचावहे याचामहे इति आत्मनेपदे रूपाणि वर्तन्ते। एवं रीत्या इतरेषामपि धातूनां भवद्भिः ज्ञेयं। परस्मैपदी धातूनां आत्मनेपदी धातूनां उभयपदी धातूनां च रूपाणि दशसु लकारेषु भिन्नानि भिन्नानि भवन्ति। अतः परस्मैपदी धातुरूपाणि आत्मनेपदी धातुरूपाणि उभयपदी धातुरूपाणि च क्रमेण दशसु लकारेषु दीयन्ते। आदौ अत्र क्रमेण भवन्तः श्रोतुं पारयन्ति। यथा तत्र दशलकारः लट् लकारः लिट् लकारः लुट् लकारः लृट् लकारः लोट् लकारः लङ् लकारः विधिलिङ् लकारः आशीर्लिङ् लकारः लुङ् लकारः लृङ् लकारश्च एवं रीत्या दशलकाराः भवन्ति। एतेषां दशलकाराणां विषये चर्चा अस्माभिः अन्यस्मिन् अध्याये करिष्यते। इदानीम् एषु दशसु लकारेषु भूधातोः रूपाणि वयं जानीमः। यतोहि यावत्पर्यन्तं रूपाणां ज्ञानं न भवति, तिङन्तरूपाणां सुबन्तरूपाणां वा ज्ञानं यावत् न भवति, तावत्पर्यन्तं वाक्यनिर्माणं यः कोऽपि कर्तुं न पारयति। अतः भूधातोः दशसु लकारेषु रूपाणि वयं जानीमः। भवति भवतः भवन्ति, भवसि भवतः भवत, भवामि भवामः भवामः इति लट्लकारे, भवतु भवतां भवन्तु, भव भवतं भवत, भवानि भवाव भवाम इति लोट्लकारे, भवेत् भवेतां भवेयुः, भवेः भवेतं भवेत, भवेयं भवेवा भवेम इति विधिलिङ्लकारे रूपाणि भूयात् भूयास्तां भूयासुः, भूयाः भूयास्तं भूयास्त, भूयासं भूयास्वा भूयास्म इति आशीर्लिङ्लकारे रूपाणि भवन्ति। लुङ्लकारे तु अभूत् अभूताम् अभूवन्, अभूः अभूतम् अभूत, अभूवम् अभूव अभूव इति लुङ्लकारे। लृङ्लकारे अभविष्यत् अभविष्यताम् अभविष्यन्, अभविष्यः अभविष्यतम् अभविष्यत, अभविष्यम् अभविष्याव अभविष्याम, बभूव बभूवतुः बभूवुः, बभूविथ बभूवथुः बभूव, बभूव बभूविम बभूविम इति लिट्लकारे। भविता भवितारौ भवितारः, भवितासि भवितास्था भवितास्थ, भवितास्मि भवितास्वः भवितास्म इति लुट्लकारे रूपाणि भवन्ति। एवं रीत्या भूधातोः दशसु लकारेषु रूपाणि ज्ञातानि। एवं रीत्या भ्वादिगणे इतरेषामपि धातूनाम् एवं रीत्या एव रूपाणि भवन्तः वक्तुं पारयन्ति। यथा लिख् धातोः लिखति लिखिता लिखन्ति, लिखसि लिखिता लिखति, लिखामि लिखावः लिखामः इति लट्लकारे। लिलेख लिलेखतुः लिलिखुः, लिलेखिथ लिलेखतुः लिलेख, लिलेख लिलेखिव लिलेखिम इति लिट्लकारे लेखिता लेखितारौ लेखितारः। एवं रीत्या दशसु लकारेषु भूधातुवत् रूपाणि भवन्तः वक्तुं पारयन्ति। इदानीम् आत्मनेपदे दशसु लकारेषु रूपाणि पश्यामः। सेवधातोः यथा सेवते सेवेते सेवन्ते सेवसे सेवेथे सेवध्वे सेवे सेवावहे सेवामहे। लुट्लकारः तत्र सेविता सेवितारौ सेवितारः, सेवितासे सेवितासाथे सेविताध्वे सेविताहे सेवितास्वहे सेवितास्महे। तदनन्तरं लोट्लकारः सेवतां सेवेतां सेवन्तां सेवस्व सेवेथां सेवध्वं सेवे सेवावहे सेवामहे। लङ्लकार असेवत असेवेताम् असेवन्ता असेवथा असेवेथाम् असेवध्वं असेवे असेवावहि असेवामहि। लिट्लकारः सेविष्यते सेविष्येते सेविष्यन्ते सेविष्यसे सेविष्येथे सेविष्यध्वे सेविष्ये सेविष्यावहे सेविष्यामहे। आशीर्लिङ्लकारः सेवशिष्ट सेवशीयास्तां सेवशीरन् सेवशिष्ठा सेवशीयास्थां सेवशीध्वं सेवशीय सेवशीवहि सेवशीमहि। एवं च लुङ्लकारे तु असेविष्ट असेविषाताम् असेविषत असेविष्ठा असेविषाथाम् असेविध्वम् असेविषि असेविष्वहि असेविष्महि। एवमेव लिट्लकारे सिषेवे सिषेवाते सिषेविरे सिषेविषे सिषेवाथे सिषेविध्वे सिषेवे सिषे विवहे सिषेविमहे इति लिट्लकारः। एवं रीत्या उभयोः पदयोः रूपाणि भवद्भिः ज्ञातानि। एवमेव केषाञ्चित् धातूनां रूपाणि उभयोः यथा याच धातोः एवं। अत्र प्रसङ्गे इदमपि ज्ञेयमस्ति यत् संस्कृतभाषायां प्रायशः 4,000 धातवः वर्तन्ते। ते च धातवः भगवता पाणिनिना दशसु लकारेषु विभक्ता सन्ति। भ्वादिगणः, अदादिगणः, ज्योत्यादिगणः, दिवादिगणः, स्वादिगणः,
तुदादिगणः रुधादिगणः तनादिगणः क्रयादिगणः चुरादिगणश्च। अत्र प्रत्येकं गणे पठितानां धातूनां मध्ये कस्यचिद् एकस्य धातोः परस्मैपद आत्मनेपदिरूपाणि भवन्तः जानन्ति चेत् तदा अन्येषां धातुरूपाणि अपि प्रायशः ज्ञातानि भवन्ति। इतरगणीयानां रूपाणि तु धातुरूपचन्द्रिकातः भवद्भिः ज्ञेयानि। इदानीं त्रिविध तिङन्त क्रियाणां वाक्ये प्रयोगं कुर्मः। लट् लकारे भवति भवता भवन्ति भवसि भवता भवत् भवामि भवामः भवामः इति नवरूपाणि भवन्ति। प्रत्येकं रूपस्य प्रयोगः कथं कर्तुं शक्यते? सः भवति, तौ भवतः, ते भवन्ति, त्वं भवसि, युवां भवथः, यूयं भवथ, अहं भवामि, आवां भवावः, वयं भवामः। एषु वाक्येषु परस्मैपदी धातुरूपं वाक्ये प्रयुक्तं वर्तते। एवमेव आत्मनेपदी धातुरूपमपि प्रयोक्तुं शक्यते। यथा सः सेवते, तौ सेवेते, ते सेवन्ते, त्वं सेवसे, युवां सेवेथे, यूयं सेवध्वे, अहं सेवे, आवां सेवावहे, वयं सेवामहे। एवमेव उभयपदी धातुरूपाणामपि वाक्ये प्रयोगं कर्तुं शक्यते। इदानीं प्रथम मध्यम उत्तम प्रयोग विषयः। सः याचति याचते, तौ याचतः याचेते इत्यादि क्रमेण ज्ञेयम्। अत्र प्रसंगे इदम् अवधेयमस्ति यत् युष्मद् शब्दस्य प्रयोगे मध्यम पुरुषस्य प्रयोगो भवति, अस्मद् शब्दस्य प्रयोगे तु उत्तम पुरुषस्य प्रयोगः भवति। एवं रीत्या उदाहरणानि यथा अहं भवामि, वयं भवामः, आवां भवावः इत्यादीनि प्रयोगानि भवन्ति। परस्मैपदम् आत्मनेपदम् इति शब्दाभ्यां शब्दमर्यादया लभ्यते, परन्तु इत्थंभूतस्य भेदस्य परिपालनं संस्कृतवाङ्मये न पूर्णरूपेण अभिलक्ष्यते। अपितु संस्कृतस्य कविभिः एतादृशभेदम् अनादृत्य यथेच्छम् उभयोः पदयोः प्रयोगः व्यधायि। यथा मालविकाग्निमित्रे कविकुलगुरु कालिदासस्य प्रयोगः निदेशम् इदानीं श्रोतुम् इच्छामि। अत्र श्रवणक्रियायाः फलं स्वं प्रत्येव, तथापि परस्मैपदी धातोरेव प्रयोगः कृतः। एवमेव शाकुन्तलेऽपि उत्कण्ठा साधारणं परितोषम् अनुभवामि, रघुवंशेऽपि यावद्यते साधयितुं त्वदर्थम् इत्यादि। अत्र सर्वत्रापि फलं तावत् स्वं प्रति गच्छति, तथापि तिङन्तस्य प्रयोगः विपरीते अर्थे कृतः। न च यो धातु उभयपदी तत्रैव उपर्युक्त भेदः पाल्यते, यश्च धातु परस्मैपदी आत्मनेपदी वा तत्र एषः भेदः न परिपाल्यते इति केनचित् वाच्यं। यतः कादम्बर्यां राजा ससूनोश्चन्द्रपीडः इति नाम चकार, शुकनोऽपि विप्रजनोचितं वैशम्पायन इति नाम चक्रे। अत्र वाक्ये एकस्मिन्नेव अर्थे चकार चक्रे इति क्रियाद्वयं प्रयुक्तमस्ति। अतः वक्तुं शक्यते एतेषाम् उभयपद प्रयोगाणां कविभिः पूर्णरूपेण कुत्रापि न समादृतः। अतः अद्यत्वे उभयोपदयो यथेच्छं प्रयोगः कर्तुं शक्यते। तत्र कश्चित् नियमः नास्ति यत् स्वं प्रति फलं गच्छति चेत् तदानीम् आत्मनेपदी धातोः प्रयोगः, अन्यं प्रति क्रियाया फलं गच्छति चेत् तदा परस्मैपदी धातोः प्रयोगः इति सर्वम् अविचिन्त्य स्वतन्त्ररूपेण परस्मैपदधातोः आत्मनेपदधातोश्च प्रयोगः कर्तुं शक्यते। अत्र एतदपि ज्ञेयमस्ति यत् केषाञ्चित् धातूनाम् आत्मनेपदिरूपाणि भवन्ति, केषाञ्चित् तु परस्मैपदी, केषाञ्चित् तु उभयपदिरूपाणि भवन्ति। यथा नम धातु, भ्रम धातु, गम धातु, एतेषां धातूनां रूपाणि केवलं परस्मैपदे भवन्ति, किन्तु केषाञ्चित् धातूनां रूपाणि केवलम् आत्मनेपदिषु भवन्ति। यथा सेव धातु, एद धातु इत्यादि। पच धातु तु उभयपदी, अतः अस्य धातोः उभयोपदयो रूपाणि दृश्यन्ते। इदानीम् अस्माभिः आत्मनेपद परस्मैपदे विषये ज्ञातम्। अधुना वाक्यनिर्माणकाले पदानां कुत्र प्रयोगः कर्तव्यः, अर्थात् पदानां क्रमः कः भवेत् इत्यस्मिन् विषये चर्चा अस्माभिः क्रियते। अथ खलु
परमकारुणिकेन भगवता पाणिनिना महता प्रयत्नेन सूत्राणि प्रणीतानि, परं तत्र न किमपि सूत्रं वाक्ये पदानां क्रमव्यवस्थापकम् इति। अतः पदानां क्रमविषयक प्रयोगे वक्तॄणां कामाचारः तथापि संस्कृतवाङ्गमयालोडने सति क्वचिन्नियतान् पूर्वी वर्तते इति न अपलापम् अर्हति। अतः वाक्ये कीदृशः पदानां क्रमः इति विषये अवश्यं किञ्चित् वेदितव्यम् अस्माभिः। उपाख्यानोपक्रमः प्रायेण अस्ति न क्रियते। अस्त्ययोध्यायां चूडामणिर्नाम क्षत्रियः इत्यादि। किन्तु अत्र इदमपि गेयं घटमानय आनय घटम् इत्येवं रीत्या वाक्ये पदानां यथेष्टम् अभिसम्बन्धः क्रियते। अनेन सर्वत्रापि पदानां कश्चिन् नियतः क्रमो नास्ति इत्यपि उक्तं भवति। किञ्च यस्य येन अस्ति सम्बन्धो दूरस्थेनापि तस्य सह इति व्यवहित विप्रकृष्टोऽपि सो अवगम्यते, तथापि नात्र निरवग्रहं प्रभवन्ति वक्तारो वक्तुं लोको हि वारयति इच्छति च क्रमं कञ्चित्। अतः एव अक्रमता स्थानस्थपदता संकीर्णता चेति दोषत्रितयं वाक्यगतं निर्दिशन्ति अलङ्कारिकाः। अक्रमता यथा कला च सा कान्तिमती कलावतस्त्वमस्य लोकस्य च नेत्रकौमुदी इति कुमारसम्भवे उक्तमस्ति। वस्तुतः अत्र पद्ये त्वम् इति पदस्य अनन्तरं चकारो युक्तः। अस्थानस्थपदता यथा हितान्नया संशृणुते किं प्रभुः इति किरातार्जुनीये अस्ति। अत्र तु संशृणुते इत्यतः पूर्वं नयः स्थितिरुचिता। संकीर्णता यथा चन्द्रं मुञ्च कुरंगाक्षिमानं पश्य नभोऽङ्गने, अत्र नभोऽङ्गने चन्द्रं पश्यमानं मुञ्च इति क्रमो युक्तः, अर्थात् ज्यायान् वर्तते। संस्कृतवाक्येषु पदानां क्रमव्यवस्था विषये आधुनिक भारतीय भाषावद् एव भवति। अर्थात् क्रमव्यवस्था यथा हिंदी भाषा इत्यादिषु वर्तते तथैव भवति। आदौ कर्तृबोधकं पदं, ततश्च कर्मबोधकं पदं, ततः परं क्रियाबोधकं पदं। यथा रामः सीतां परिणिनाय, राम ने सीता से विवाह किया। अत्र वाक्ये रामः इति कर्तृबोधकं पदं प्रयुक्तं, ततः सीताम् इति कर्मबोधकं पदं, ततश्च क्रियापदं परिणिनाय इति प्रयुक्तम्। कर्तृकर्म क्रिया शब्दानां क्रमः गद्यग्रन्थेषु तावत् सा तु महाश्वेताया एव मुखम् अवलोकितवती इति कादम्बर्यां महीपतिस्तं विद्येश्वरं स बहुमानं विससरज इति दशकुमारचरिते वर्तते। काव्येषु नाटककाव्येषु च कर्तृ कर्म क्रियापदानां क्रमः बहुषु स्थलेषु सुष्ठु पालितः। यथा रघूणाम् अन्वयं वक्षे इति रघुवंशे, तृणां छिन्धि पापे रतिमा कृथाः इति भर्तृहरिणा प्रोक्तं, बदनकमलकं शिशोः स्मरामि इति उत्तररामचरिते, असिरगात्रं गात्रं सपदि लवस्ते विकरतु इति मालती माधवे। विशेषणबोधकानि पदानि च तत्तत् संज्ञा पदेभ्यः पूर्वं प्रयुज्यन्ते यत् संज्ञार्थैः सह अविच्छिन्नानि भवन्ति। क्रियाविशेषणान्यपि तत्तत् क्रियापदेभ्यः पूर्वं प्रयुज्यन्ते यत् क्रियार्थं विशेषयन्ति। उपर्युक्तं वाक्यं रामः सीतां परिणिनाय इति विशेषणेन क्रियाविशेषणेन च सार्धम् इत्थं लिख्यते। नृणां श्रेष्ठो रामो धर्मज्ञां सर्वयोषित गुण अलंकृतां सीतां विधिना परिणिनाय। अत्र वाक्ये क्रियाविशेषणं पदं विधिना तृतीयान्तत्वात् स्वरूपतः अक्रियाविशेषणत्वेपि अर्थदृष्ट्या क्रियाविशेषणमेव विधिना विधानतः इत्याशयः। अन्यानि उदाहरणानि यथा देवो रघुपतिस्तिष्ठति इति उत्तररामचरिते, उपाद्य विद्यो गुरुदक्षिणार्थी कौतस्तं प्रपेदे इति रघुवंशे। वस्तुतस्तु संस्कृतभाषायां पदानि न केवलं सामान्यतः अपितु विशेषतो विकृतरूपेण प्रयुज्यन्ते। अर्थात् वाक्यनिर्माणकाले पदक्रमो यथा कथञ्चित् प्रयोक्तुं शक्यते। एवं क्रियमाणेऽपि वाक्यार्थे न लेशोऽपि अर्थविपरिणामो जायते, न च वाक्यार्थबोधे विलम्बः इति। यथा गामानय आनय गां वाक्यद्वयाद् एकस्यैव अर्थस्य प्रतीति, तथा च उपर्युक्तवाक्यमपि रामः सीतां परिणिनाय, सीतां परिणिनाय रामः, सीतां रामः परिणिनाय, परिणिनाय सीतां रामः, परिणिनाय रामः सीताम् इत्येवं रीत्या यस्मिन् कस्मिन्नपि क्रमेण लिखितुं शक्यते। एषु सर्वेषु वाक्येषु पदक्रमः कश्चिदपि भवतु, किन्तु कर्तृकर्मक्रियापदानि तु रामः सीतां परिणिनाय इत्येव भवन्ति।
बोधश्च रामकर्तिकः सीताकर्म को भूत अनद्यतन परोक्ष वृत्ति परिणया इति अर्थो येन केनापि पदक्रमेण शक्यो वक्तुम् अत्र वक्तॄणां कामाचारः कर्त्रादीनि पदानि च सुबन्तत्वात् तिङन्तत्वात् च क्षिप्रमेव बुद्धिरूढानि भवन्ति। एषः न्यासक्रमः आङ्ग्लभाषादिषु न धर्तुं शक्यते। यथा कृष्णा सौ राधा इति वाक्यस्य यदि क्रमः विक्रियते तर्हि यदर्थबोधनाय प्रयुक्तं ततो भिन्नार्थ आधायकं भविष्यति। अतः आङ्ग्लभाषादिषु वाक्यानां न्यासक्रमविशेषः अवश्यम् अविकृतो विधेयः इति। विशेषणक्रियाविशेषणयोः वाक्येषु क्रमप्रकारः पूर्वा सामान्यतया प्रतिपादितं यत् विशेषण क्रिया विशेषण पदानां प्रयोगा संज्ञा क्रियापदेभ्यः प्राक् क्रियते, किन्तु संस्कृतवाक्य निर्माणे तत्क्रमम् अनादृत्य आदिमध्यवसानेष्वपि प्रयोगः कर्तुं शक्यते। क्रियापदं विशेष विशेषणयोः मध्ये प्रयुज्य पूर्वोक्तवाक्यम् एवं निर्मातुं शक्यते। नृणां श्रेष्ठो रामो धर्वज्ञां सर्वयोषितगुणलङ्कृतां परिणिनाय सीताम्। इदानीं क्वचिच्च नियतान् पूर्वी अस्ति इत्यपि वयं पश्यामः। कथायाः आरम्भः अस्ति अथवा आसीत् इत्यादि क्रियाभिः सह एव भवति। यथा अस्ति गोदावरी तीरे विशालः शाल्मलीतरुः इति हितोपदेशे, अस्ति मगधदेशे शिखरीभूता पुष्पपुरी नाम नगरी इति दशकुमारचरिते, अभूत् अभूत्पूर्वो राजा चिन्तामणि नामकः इति वासवदत्ते। इदानीं षष्ठ्यन्तपदानि प्रायशः स्व अनियोगिवाचकात् प्राक् प्रयुज्यन्ते। यथा राज्ञा पुरुषः जगतः पितरौ वन्दे इत्यादि। संबोधनान्तं पदं वाक्यस्यादौ प्रयोक्तव्यं। यथा तात कयेष बालः इति दशकुमारचरिते, सखे पुण्डरीक नैतद्भवतो अनुरूपम् इति कादम्बर्याम् आर्यपुत्र यमस्मि इति शाकुन्तले, क्रियारूपं संज्ञासम्बन्धिरूपं वा विधेयबोधकं पदं सदैव वाक्यान्ते प्रयोक्तव्यं, यतो हि पदमिदं वाक्य अभिव्यक्तार्थं पूरयति। यथा भवान् गच्छतु इकः स्थाने यण् भवति इत्यादि। कदाचित्तु वाक्यार्थं प्रबलं कर्तुं विधेयबोधकं पदमादौ प्रयुज्यते। यथा भवेयुः तावत् प्राणादया पञ्चजना मध्यान्दिनीनाम् इति शङ्कराचार्येण शाङ्करभाष्ये, आस्तां तावत् सर्वम् इदम् इति कादम्बर्याम्, उत्सर्पिणी खलु महतां प्रार्थना इति शाकुन्तले, एवं भवितव्यमेव तेन इति उत्तररामीचरिते। एवं यदा प्रश्नबोधकवाक्येषु प्रश्नबोधकाव्ययपदं न प्रयुज्यते तदा विधेयबोधकं पदमादौ प्रयोज्यं। यथा स्मरसि च तद उपान्तेष्व आवयोः वर्तनानि इति उत्तररामचरिते। सह ऋते बिना अलम् इत्यादि शब्दानां प्रयोगः संज्ञा सर्वनामपदयोगे सति प्रायः तत्तत् संज्ञा सर्वनामपदानां परं क्रियते। यथा रामेण सह ईश्वरादृते इत्यादि। विस्मयादि बोधकं पदं प्रायः वाक्यस्य आदौ प्रयुज्यते। यथा ह हन्त हन्त नलनीं गज उज्जहार, अव्येषु तु पुनः खल्वादयो वाक्यादौ निषिद्धा भवन्ति। तं तु देशं न पश्यामि यत्र भ्राता सहोदरा, ये पुनरधर्मेण ऐधते जनो न धर्मेण इति मते स्थितास्ते भ्रान्ताः। किन्तु जातु इत्याकारक शब्दोपि वाक्यादौ न प्रयुज्यते प्रायेण। यथा न जातु कामः कामानाम् उपभोगे शाम्यति। एतावत् पर्यन्तं पदक्रम विषये या व्यवस्था दर्शिता सा एव साध्वी पदविपर्यये तु असाध्वी इति न मन्तव्यं। किन्तु संस्कृतवाङ्मये उपर्युक्त सरणी विपुलतया अवलोक्यते इत्यलम्। एवं रीत्या अस्माभिः अस्मिन् अध्याये किं किं ज्ञातम् इत्युक्ते भावे प्रयोगः कथं विधेयः, तत्र के नियमः परिपालनीयः इति अस्माभिः ज्ञातं। तदनन्तरं कर्मणि प्रयोग विषये अस्माभिः ज्ञातम्, अर्थात् कर्मणि वाक्ये कर्मणि प्रथमा भवति, कर्तरि तृतीया भवति, तिङन्तपदं च कर्मानुरोधेन भवति। एवं च भावे प्रयोगे तु अस्माभिः ज्ञातं यत् अकर्मकेभ्यः धातुभ्यः एव भावे प्रयोगः भवन्ति। तत्र भावे प्रयोगेषु कर्मपदं कदापि न भवति। तिङन्तं च सर्वदा एकवचनबोधकम् एव भवति। एवं च कर्तरि तृतीया विभक्ति भवति। कर्तरि प्रयोगे तु कर्तरि प्रथमा भवति, कर्मणि द्वितीया भवति, तिङन्तं पदं च कर्तृनुसारम् आयाति। एवं च एतेषां त्रयाणां प्रयोगः अस्माभिः ज्ञातः। तदनन्तरं धातुविषये अस्माभिः चर्चा कृता। दशसु लकारेषु भूधातोः एदधातोः च रूपाणि ज्ञातानि, परस्मैपदधातोः आत्मनेपदधातोश्च रूपाणि अस्माभिः ज्ञातानि। तदनन्तरम् अस्माभिः एतदपि ज्ञातं यत् केषां शब्दानां
प्रयोगे वाक्ये कुत्र तेषां स्थितिः भवेत् इत्यादि सर्वम् अस्मिन् अध्याये अधीतम्। अतः मन्ये भवन्तः एतेन उपकृताः, किञ्च एनं पाठं वारं वारं श्रुत्वा भवन्तः इतोपि अग्रे ज्ञास्यन्ति इति अलम् अनेन अध्यायेन। धन्यवादः।